श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। आशुशिशानः शिशानो वृषभः वृषभो न युद्धः युद्धो घनाघनः घनाघनः क्षोभनः क्षोभनश्चर्षणीनाम् चर्षणीनामिति चर्षणीनाम् सङ्क्रन्दनो निमिषः सङ्क्रन्दन इति सङ्क्रन्दनः अनिमिष एकवीरः अनिमिष इत्यनिमिषः एकवीरः शतम् एकवीर इत्येकवीरः शतकम् सेनाः सेना अजयत् अजयत् साकम् साकमिन्द्रः इन्द्र इतीन्द्रः सङ्क्रन्दनेनानिमिषेण सङ्क्रन्दनेनेति सङ्क्रन्दनेन अनिमिषेण जिष्णुना अनिमिषेणेत्यनिमिषेण जिष्णुना युत्कारेण युत्कारेण दुष्यवनेन युत्कारेणेति युत्कारेण दुष्यवनेन धृष्णुना दुष्यवनेनेति दुःस्यवनेन धृष्णुनेति धृष्णुना तदिन्द्रेण इन्द्रेण जयत जयत तत्सहध्वम् सहध्वं युधः युधो नरः नर इषुहस्तेन इषुहस्तेन वृष्णाः इषुहस्तेनेति इषुहस्तेन वृष्णेति वृष्णाः स इषुहस्तैः इषुहस्तैः सह इषुहस्तैरिति इषुहस्तैः स निषङ्गिभिः निषङ्गिभिर्वशी निषङ्गिभिरिति निषङ्गिभिः वशी सर्गस्रष्टा सर्गस्रष्टा सह सर्गस्रष्टेति संस्रष्टाः स युधः युध इन्द्रः इन्द्रो गणेन गणेनेति गणेन सगंसिष्टजित् सोमपाः सगंसिष्टजिदिति सगंसिष्टजित् सोमपा बाहुषद्धि सोमपा इति सोमपाः बाहुषद्भ्योर्ध्वधन्वा बाहुषद्धीति बाहुषद्धि ऊर्ध्वधन्वा प्रतिहिताभिः ऊर्ध्वधन्वेत्योर्ध्वधन्वाः प्रतिहिताभिरस्ता प्रतिहिताभिरिति प्रतिहिताभिः अस्तेत्यस्ता बृहस्पते परिदीय दीया रथेन रथेन रक्षोः रक्षोः मित्रान् रक्षोहेति रक्षः अमित्रागम् अपबाधमानः अपबाधमान इत्यपबाधमानः प्रभञ्जन् सेनाः प्रभञ्जन्निति प्रभञ्जन् सेनाः प्रवृणः प्रवृणो युधा प्रवृण इति प्रवृणः युधा जयन् जयन्नस्माकम् अस्माकमेधि येध्यविदा अविदा रथानाम् रथानामिति रथानाम् गोत्रभिदम् गोविदम् गोत्रभिदमिति गोत्रभिदम् गोविदम् वज्रबाहुम् गोविदमिति गोविदम् वज्रबाहुम् जयन्तम् वज्रबाहुमिति वज्रबाहुम् जयन्तमज्म अज्म प्रवृणन्तम् प्रवृणन्तमोजसा प्रवृणन्तमिति प्रवृणन्तम् ओजसेत्योजसा इमगम् सजाताः सजाता अनु सजाता इति सजाताः अनुवीरयध्वम् वीरयध्वमिन्द्रम् इन्द्रगम् सखायः सखायो नो अनुसम् सगम् रभध्वम् रभध्वमिति रभध्वम् बलविज्ञायस्थविरः बलविज्ञाय इति बलविज्ञायः स्थविरः प्रवीरः प्रवीरः सहस्वारे प्रवीर इति प्रवीरः सहस्वारवादी वादी सहमानः सहमान उग्रः उग्र इत्युग्रः अभिवीरो अभिसत्त्वा अभिवीर इत्यभिवीरः अभिसत्त्वा सहोजाः अभिसत्त्वेत्यभिसत्त्वाः सहोजा जैत्रम् सहोजा इति सहजाः जैत्रमिन्द्र इन्द्ररथम् रथमा आदिष्ठ तिष्ठ गोविद गोविदिति गोविद अभिगोत्राणि गोत्राणि सहसा सहसा गाहमानः गाहमानो दायः अदायो वीरः वीरः शतमन्योः
शतमन्युरिन्द्रः शतमन्युरिति शतमन्युः इन्द्र इतीन्द्रः दुष्यवनः प्रतनाशात् दुष्यवन इति दुहोत्यवनः प्रतनाशादयुध्यः अयुध्योऽस्माकम् अस्माकम् सेनाः सेना अवदु प्रयुत्सो युत्स्विति युत्सो इन्द्र आसाम् नेता नेता बृहस्पतिः बृहस्पतिर्दक्षिणा दक्षिणा यज्ञः यज्ञः पुरः पुरयेतो एतु सोमः सोम इति सोमः देवसेनानामभिभञ्जतीनाम् देवसेनानामिति देवसेनानाम् अभिभञ्जतीनाम् जयन्तीनाम् अभिभञ्जतीनामित्यभिभञ्जतीनाम् जयन्तीनाम् मरुतः मरुतो यन्त्वग्रे अग्र इत्यग्रे इन्द्रस्य वृष्णः वृष्णो वरुणस्य वरुणस्य राज्ञः राज्ञ आदित्यानाम् आदित्यानाम् मरुताः मरुतागुं श्रद्धः श्रद्ध उग्रम् उग्रमित्युग्रम् महामनसाम् भुवनच्यवानाम् महामनसामिति महामनसा भुवनच्यवानाम् घोषः भुवनच्यवानामिति भुवनच्यवानाम् घोषो देवानाम् देवानाम् जयताम् जयतामुदस्थाद् अस्तादित्यस्थाद् अस्माकमिन्द्रः इन्द्रः समृतेषु समृतेषु ध्वजेषु समृतेष्विति समृतेषु ध्वजेष्वस्माकम् अस्माकं या इषवः इषवस्ताः सा जयन्तो जयन्त्विति जयन्तो अस्माकम् वीराः वीरा उत्तरे उत्तरे भवन्तो उत्तर इत्युत्तरे भवन्त्वस्मान् अस्मानो उदेवाः देवा अवदा हवेषु हवेष्विति हवेषु उद्धर्षय हर्षय मघवन् मघवन्नायुधानि मघवन्निति मघवन् आयुधान्युत् उत्सत्त्वनाम् सत्त्वनाम् मामगानाम् मामगानाम् महागुंसि महागुंसीति महागुंसि उद्वृत्रहन् वृत्रहन् वाजिनान् वृत्रहन्निति वृत्रहन् वाजिनाम् वाजिनानि वाजिनान्युत् उद्रथानाम् रथानाम् जयताम् जयतामेतो एतु घोषः घोष इति घोषः प्रेत इत जयत जयतानरः नरस्थिराः स्थिरावः वः सन्तु बाहवः बाहव इति बाहवः इन्द्रो वः शर्म शर्म यच्छतो यच्छत्वनाधृष्याः अनाधृष्या यथा अनाधृष्या इत्यनाधृष्याः यथा सथ असथेत्यसथ अवधृष्टा परा अवधृष्टेत्यवधृष्टा परापद पदशरव्ये शरव्ये ब्रह्मसगुंसिता ब्रह्मसगुंसितेति ब्रह्मसगुंसिता यच्छामित्रान् अमित्रान् प्रविश विषमा महिषाः येषाङ्गम् कञ्चन चरोत् उच्छिषः शिष इति शिषः वर्माणि ते वर्मभिः वर्मभिश्चादयामि वर्मभिरिति वर्मभिः चादयामि सोमः सोमस्वा राजाः राजामृतेन अमृतेनाभि अभिवस्ताम् वस्तामिति वस्ताम् पुरोर्वरीयः वरीयो वरिवः वरिवस्ते ते अस्तु अस्तु जयन्तम् जयन्तम् त्वाम् त्वामनो अनुमदन्तु मदन्तु देवाः देवा इति देवाः यत्र बाणाः बाणाः सम्पदन्ति सम्पदन्ति कुमाराः सम्पदन्तीति सम्पदन्ति कुमारा विशिखाः विशिखा इव विशिखा इति विशिखाः इवेतीव इन्द्रो नस्तत्र तत्र वृत्रः वृत्रः विश्वाः वृत्रहेति वृत्रः विश्वाः शर्म विश्वाहेति विश्वः शर्म यच्छतो यच्छत्विति यच्छतो प्राजीवनो अनुप्रदिशम् प्रदिशम् प्रदिशमिति प्रादिशम् रेहि इहि विद्वान् विद्वान् अग्नेः अग्नेरग्ने अग्ने पुरो अग्निः पुरो अग्निर्भव पुरो अग्निरिति पुरः अग्निः भवेह
इहेदीह विश्वा आशाः आशादीद्यानः दीद्यानो विभाहि बाह्योर्जम् ऊर्जन्नः नो देहि देहि द्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पद इति चतुःपदे प्रबद्धमग्निना अग्निना नागम् नागमुख्यम् मुख्यको हस्तेषु हस्तेषु बिभ्रदः बिभ्रद इति बिभ्रदः दिवः पृष्ठगं सुवः सुवर्गत्वा गत्वा मिश्राः मिश्रा देवेभिः देवेभिराद्धम् आद्धमित्याद्धम् पृथिव्या अहमुदन्तरिक्षम् अन्तरिक्षमा आरुहम् अरुहमन्तरिक्षात् अन्तरिक्षाद्दिवम् दिवमा आरुहम् अरुहमित्यरुहम् दिवो नागस्य पृष्ठात् सुवः सुवर्ज्योतिः ज्योतिरगाम् अगामहम् अहमित्यहम् सुवर्यन्तः यन्तो नाप अपेक्षन्ते ईक्षन्त आद्याम् यानो रोहन्ति रोहन्ति रोदसी इति रोदसी यज्ञये ये विश्वतोधारकम् सुविद्वागुंसः विश्वतोधारमिति विश्वतः धारम् सुविद्वागुंसो विदेधिरे सुविद्वागुंस इति सुविद्वागुंसः विदेधिर इति विदेधिरे अग्ने प्रेहि इहि प्रथमो देवयताम् चक्षुः देवयतामिति देवयताम् चक्षुर्देवानाम् उत मर्त्यानामिति मर्त्यानाम् यक्षमाणा भृगुभिः सजोषाः भृगुभिरिति भृगुभिः सजोषाः सुवः सजोषा इति सजोषाः सुवर्यन्तो यन्तु यजमानाः स्वस्ति स्वस्तीति स्वस्ति नक्तोषा सा समनसा विरूपे समनसेति सा मनसा विरूपे धापयेते विरूपे इति विरूपे धापयेते शिशुम् धापयेते इति धापयेते शिशुमेकम् एकम् समीची इति समीची क्षामा रुक्मो अन्तर्वि विभाति भाति देवाः अग्निम् धारयन् द्रविणोदाः इति द्रविणः अग्ने सहस्राक्षशतमूर्धन् सहस्राक्षेति सहस्राक्ष शतमूर्धन् शतमूर्धन्निति शतमूर्धन् शतम् ते प्राणाः सहस्रम् प्राणा इति प्राणाः सहस्रमपानाः अपाना इत्यपानाः सहस्रस्य राय ईशिषे तस्मै ते विधेम वाजाय स्वाहेति स्वाहा सुपर्णोऽसि सुपर्ण इति सुपर्णः असि गरुत्मान् पृथिव्यागुं सीदपृष्ठे पृथिव्याः भासान्तरिक्षमा आवृणज्योतिषा दिवमुद उत्तभान तेजसा दिशवुद उत्तृगुंहेति तृगुंह आजुह्वानः सुप्रतीकः आजुह्वान इत्याजुह्वानः सुप्रतीकः पुरस्ताद् सुप्रतीक इति सुप्रतीकः पुरस्तादग्ने स्वां योनिमा साध्येति साध्या अस्मिन् सधस्थे अधि सधस्थ इति सधस्थे उत्तरस्मिन् विश्वे देवा यजमानश्च
प्रसीदत सीदतेति सीदत प्रेद्धो अग्ने प्रेद्ध इति प्रयुद्धः अग्ने दीदिः दीदिः पुरः पुरो नः नोजस्रया अजस्रया सूर्या यविष्ठ यविष्ठेति यविष्ठ वागो शश्वन्तः शश्वन्त उपयन्ति यन्ति वाजाः वाजा इति वाजाः विधेमते ते परमे परमे जन्मन्नग्ने अग्ने विधेम विधेम स्तोमैः स्तोमैरवरे अवरे सधस्थे सधस्थ इति सधस्थे यस्माद् योनेः योनेरुदारिथ उदारिथायजे उदारिथेत्युद् आरिथ यजेत तं प्रत्वे त्वे हविवंशि त्वे इति त्वे हविवंशि जुहुरे जुहुरे समिद्धे समिद्ध इति संयुद्धे तागुं सविदुः सविदुर्वरेण्यस्य वरेण्यस्य चित्रा अहं वृणे वृणे सुमतिं विश्वजन्यां सुमतिमिति सोमतिं विश्वजन्यामिति विश्वजन्याम् यामस्य अस्य कण्वः कण्वो अदुहत् प्रपीनागुं सहस्रधारां प्रपीनामिति प्रपीनाः सहस्रधारां वयसा सहस्रधारामिति सहस्रधाराः वयसा महीङ्गामिति गां सप्तते ते अग्ने समिधः सप्त समिध इति संविधः सप्त जिह्वाः सप्त सप्त ऋषयः सप्त धाम प्रियाणीति प्रियाणि सप्तहोत्राः सप्तधा सप्तधेति सप्तधा यजन्ति सप्तयोनीः योनीरा प्रणस्वा घृतेनेति घृतेन ईदृङ् च चान्यादृङ् अन्यादृङ् च चैतादृङ् एतादृङ् च प्रतिदृङ् च प्रतिदृङ् इति प्रतिदृङ् च मिदश्च संविदश्च संविद इति संविदः सभरा इति सभराः शुक्रज्योतिश्च शुक्रज्योतिरिति शुक्रज्योतिः चित्रज्योतिश्च चित्रज्योतिरिति चित्रज्योतिः सत्यज्योतिश्च सत्यज्योतिरिति सत्यज्योतिः ज्योतिष्मानिश्च सत्यश्च सप्तपाः ऋतपाश्च ऋतपा इत्यृतपाः चात्यगुंहाः अत्यगुंहा इत्यति अगुंहाः ऋतजिच्च ऋतजिदित्युतजित् च सत्यजित् सत्यजिदिति सत्यजित् च सेनजित् सेनजिदिति सेनजित् च सुषेणश्च सुषेण इति सुषेणः अन्त्यमित्रश्च अन्त्यमित्र इत्यन्ति अमित्रः च दूरे अमित्रश्च दूरे अमित्र इति दूरे अमित्रः च गण इति गणः ऋतश्च च सत्यश्च च ध्रुवश्च च धरुणश्च च धर्ता च विधर्ता च विधर्तेति विधर्ता च विधारयः विधारय इति विधारयः ईदृक्षास एतादृक्षासः एतादृक्षास ऊषुणः सुनः न सदृक्षासः सदृक्षासः प्रतिसदृक्षासः प्रतिसदृक्षास इति प्रतिसदृक्षासः येतन इतरेतीतन मिदासश्च च संविदासः संविदास इति संविदासः गणः न ऊतये सभरसः सभरसो मरुतः सभरस इति सभरसः मरुतो यज्ञे अस्मिन्
अस्मिन्निन्द्रम् इन्द्रम् दैवीः दैवेर्विषः विशो मरुतः मरुतोऽनुवर्त्मानः अनुवर्त्मानो यथा अनुवर्त्मान इत्यनो वर्त्मानः यथेन्द्रम् इन्द्रम् दैवीः दैवेर्विषः विशो मरुतः मरुतोऽनुवर्त्मानः अनुवर्त्मान एवम् अनुवर्त्मान इत्यनो वर्त्मानः एवमिमम् इमं यजमानम् यजमानम् दैवीः दैवीश्च च विषः विशो मानुषीः मानुषीश्च चानुवर्त्मानः अनुवर्त्मानो भवन्तो अनुवर्त्मान इत्यनो वर्त्मानः भवन्विति भवन्तो जीवो तस्यैव इव भवति भवति प्रतीकम् प्रतीकं यत् यद्वर्मी वर्मी याति याति समदा समदामुपस्थे समदामिति समदाम् उपस्थयेद्युपस्थे अनाविद्धया तनुवा अनाविद्धयेत्यनाविद्धया तनुवाजय जयत्वम् पगुंसः सत्त्वा त्वावर्मणः वर्मणो महिमा महिमा पिबर्दो पिबर्तिति पिबर्दो धन्वनागाः गाधन्वना धन्वनाशिम् आजिञ्जयेम जयेम धन्वना धन्वना तीव्राः तीव्राः समदः समदो जयेम समद इति समदः जयेमेति जयेम धनुः शत्रोः शत्रोरपकामम् अपकामम् गृणोति अपकाममित्यपकामम् गृणोति धन्वना धन्वना सर्वाः सर्वाः प्रदिशः प्रदिशो जयेम प्रदिश इति प्रादिशः जयेमेति जयेम रक्ष्यन्तीव इवेत् इदा आगणीगन्ति गणीगन्ति कर्णम् कर्णम् प्रियम् प्रियगुम् सखायम् सखायम् परिषस्वजाना परिषस्वजानेति परिषस्वजाना योषेव इव शिङ्क्ते शिङ्क्ते वितता वितताधि विततेति वितता अधिधन्वन् धन्वन्त्या ज्या इयम् इयगुम् समने समने पारयन्ति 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 ते आचरन्ति ते इति ते आचरन्ति समना आचरन्ति इत्याचरन्ति समनेव इव योषा योषा माता मातेव इव पुत्रम् पुत्रम् बिभृतामुपस्थे उपस्थजित्युपस्थे अपशत्रून् शत्रून् विद्यता विद्यतागुम् संविधाने संविधाने आत्मी संविधाने इति संविधाने आत्मी इमे आत्मी इत्यात्मी इमे विस्फुरन्ति इमे इमे विस्फुरन्ति अमित्रान् विस्फुरन्ति इति विस्फुरन्ति अमित्रानित्यमित्रान् बह्वीनां पिता पिता बहुः बहुरस्य अस्य पुत्रः पुत्रश्चिष्टा चिष्टा कृणोति समना समना भगत्य अवगत्येत्यवगत्य इषुधिः सङ्गाः इषुधिरिदिषुधिः सङ्गाः प्रतनाः प्रतनाश्च सर्वाः सर्वाः पृष्ठे पृष्ठे निनद्धः निनद्धो जयति निनद्धयति निनद्धः जयति प्रसूतः प्रसूतयति प्रसूतः रथे तिष्ठन् तिष्ठन् नयति नयति वाजिनः वाजिनः पुरः पुरो यत्र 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 कामयते यत्र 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 कामयते सुषारथिः सुषारथिरिति सुसारथिः अभीषूणाम् महिमानम् महिमानम् पनायत पनायत मनः मनः पश्चात् पश्चादनु अनुयच्छन्ति यच्छन्ति रश्मयः रश्मय इति रश्मयः तीव्रान् घोषान् घोषान् गृण्मते गृण्मते वृषपाणयः वृषपाणयोऽश्वाः वृषपाणय इति वृषपाणयः अश्वारथेभिः रथेभिः सह
सह वाजयन्तः वाजयन्त इति वाजयन्तः अवक्रामन्तः प्रपदैः अवक्रामन्त इत्यवक्रामन्तः प्रपदैरमित्रान् प्रपदैरिति प्रपदैः अमित्रान् क्षिणन्ति क्षिणन्ति शत्रून् शत्रुगोरनपव्ययन्तः अनपव्ययन्त इत्यनपव्ययन्तः रथवाहनगो हविः रथवाहनमिति रथवाहनम् हविरस्य अस्य नाम यत्रायुधम् आयुधम् निहितम् निहितमस्य निहितमिति निहितम् अस्य वर्म वर्मेति वर्म तत्र रथमुपशग्मम् शग्मगुं सदेम सदेम विश्वाः वयम् विश्वाहेति विश्वाः वयगुं सुमनस्यमानाः सुमनस्यमाना इति सुमनस्यमानाः स्वादुषगुं सदः पितरः स्वादुषगुं सद इति स्वादु सगुंसदः पितरो वयोधाः वयोधा कृच्छ्रे श्रितः योधा इति वयोधाः कृच्छ्रे श्रितः शक्तिवन्तः कृच्छ्रे श्रित इति कृच्छ्रे श्रितः शक्तिवन्तो गभीराः शक्तिवन्त इति शक्तिवन्तः गभीरा इति गभीराः चित्रसेना इषुबलाः चित्रसेना इति चित्रसेनाः इषुबला अमृद्धाः इषुबला इति इषुबलाः अमृद्धाः सतो वीराः सतो वीरा उरवः सतो वीरा इति सतः वीराः उरवो व्रातसाः व्रातसाः इति व्रातसाः ब्राह्मणासः पितरः पितरः सोम्यासः सोम्यासः शिवे शिवेनः शिवे इति शिवे नो द्यावा पृथिवी अनेहसा द्यावा पृथिवी इति द्यावा पृथिवी अनेहसेत्यनेहसा पूषाणः नः पादो पादु दुरितात् दुरितादृतावृधः दुरितादिदिदुः इदात् ऋतावृधो रक्ष ऋतावृध इत्यृतावृधः रक्षामागिः मागिर्नः नो अघशगुंसः अघशगुंस ईशत अघशगुंस इत्यघशगुंसः ईशतेतीशत सुपर्णम् वस्ते सुपर्णमिति सुपर्णम् वस्ते मृगः मृगो अस्याः अस्यादन्तः दन्तो गोभिः गोभिः सन्नद्धा सन्नद्धा पतति सन्नद्धेति सन्नद्धा पतति प्रसूता प्रसूतेति प्रसूता यत्र नरः नरः सञ्च चवि विच च द्रवन्ति द्रवन्ति तत्र तत्रास्मभ्यम् अस्मभ्यमिषवः अस्मभ्यमित्यस्मभ्यम् इषवः शर्म शर्म यगुंसन् यगुंसन्निति यगुंसन् ऋजीते परिवृङ्धि वृङ्धिनः नोष्मा अस्मा भवतु भवतु नः नस्तनोः तनोरिति तनोः सोमो अधिब्रवीतु ब्रवीतु नः नोदितिः अदितिः शर्म शर्म यच्छतु यच्छत्विति यच्छतु आजङ्घन्ति जङ्घन्ति सानु सान्वेषाम् येषाम् जघनान् जघनागुम् उपजिघ्नते जिघ्नत इति जिघ्नते अश्वाजनिः प्रचेतसः अश्वाजनीत्यश्व अजनि प्रचेतसोऽश्वान् प्रचेतस इति प्रचेतसः अश्वान् समत्सु समत्सु चोदय समत्स्विति समत्सु चोदयेति चोदय अहिरिव इव भोगैः भोगैः पर्येति एति बाहुम् बाहुम् ध्यायाः ध्याया हेतिम् परिबाधमानः परिबाधमान इति परिबाधमानः हस्तघ्नो विश्वा हस्तघ्न इति हस्तघ्नः विश्वा वयुनानि वयुनानि विद्वान् विद्वान् पुमान् पुमान् पुमागुंसम्
उमागुं सम्परि परिपातु पातु विश्वतः विश्वत इति विश्वतः वनस्पते वीड्वङ्गः वीड्वङ्गो हि वीड्वङ्ग इति वीडु अङ्गः हि भूयाः भूया अस्मत्सखा अस्मत्सखा प्रदरणः अस्मत्सखेत्यस्मत् सखाः प्रदरणः सुवीरः प्रदरण इति प्रातरः सुवीर इति सुवीरः गोभिः सन्नद्धः सन्नद्धो असि सन्नद्ध इति सन्नद्धः असि वीडयस्व वीडयस्वास्थाता आस्थाता ते आस्थातेत्यास्थाता ते जयतु जयतु जेत्वानि जेत्वानीति जेत्वानि इवः पृथिव्याः पृथिव्याः पर्योजः ओज उद्भृतम् उद्भृतम् वनस्पतिभ्यः उद्भृतमित्युद्भृतम् वनस्पतिभ्यः वनस्पतिभ्य इति वनस्पतिभ्यः पर्याभृतम् आभृतगुं सह आभृतमित्याभृतम् सह इति सह अपामोक्ष्माणम् ओक्ष्माणम् परिगोभिः गोभिरावृतम् आवृतमिन्द्रस्य आवृतमित्यावृतम् इन्द्रस्य वज्रम् वज्रमो हविषा हविषारसम् रथय्यज यजेति यज इन्द्रस्य वज्रः वज्रो मरुता मरुता मणिकम् मणिकम् मित्रस्य मित्रस्य गर्भः गर्भो वरुणस्य वरुणस्य नाभिः नाभिरिति नाभिः सेमाम् इमान्नः नो हव्यदादिम् जुषाणः हव्यदादिमिति हव्यदादिम् जुषाणो देवरस रसप्रति हव्या गृभायेति गृभाय उपश्वासय श्वासय पृथिवीम् उदद्याम् पुरुत्रा ते पुरुत्रेति पुरुत्रा ते मनुताम् विष्ठितम् जगत् विष्ठितमिति विष्ठितम् जगदिति जगत् सदुन्दुभे दुन्दुभे सजूरिन्द्रेण सजूरिति सजूः इन्द्रेण देवैर्दूराद्दवीयः दवीयो अपसेध सेध शत्रूनिति शत्रून् आक्रन्दय बलम् बलमोजः ओजो नः न आधाः धानिः निष्टनिः स्तनिः दुरिता बाधमानः दुरितेति दुः इरा बाधमान इति बाधमानः अपप्रोथ दुन्दुभे दुच्छुनागुम् इदः इद इन्द्रस्य मुष्टिरसि असि वीडयस्व वीडयस्वेति वीडयस्व आमोः अमोरज अज प्रत्यावर्तयेमाः प्रत्यावर्तयेति प्रति आवर्तय इमाः केतुमद्दुन्दुभिः केतुमदिति केतुमद् दुन्दुभिर्वावदीति वावदीतीति वावदीति समश्ववर्णाः अश्ववर्णाश्चरन्ति अश्ववर्णा इत्यश्ववर्णाः चरन्ति नः नो नरः नरोऽस्माकम् इन्द्ररथिनः रथिनो जयन्तु जयन्त्विति जयन्तु एष वै विभोर्नाम यज्ञः सर्वगो हवै तत्र विभुभवति यत्रैयेण यज्ञेन यजन्ते एष वै प्रभोर्नाम
एष वा ऊर्जस्वान्नाम यज्ञः सर्वगो हवै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगो हवै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगो हवै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगो हवै तत्र व्यावृत्तं भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगो हवै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगो हवै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आहवै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वा अतिव्याधी नाम यज्ञः आहवै तत्र राजन्यो दिव्याधी जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषो हवै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै कृतो नाम यज्ञः कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते हरिः ॐ श्रीयकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी प्रसन्न वेङ्कटेश्वर प्रसाद सिद्धिरस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु पुनर्दर्शन प्राप्तिरस्तु।